श्रीनिवास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास कुरु कामादिफलजलबन्धनम् श्रीरामचन्द्र कृपालु भज मन शरणभयदारुणम् नवकञ्जलोचन तर्कना व्याकरण लिटिल बैक यू वांट टू फिक्स द लाइट श्रीराम श्रीराम देवोत्तमा देवता सार्वभौम अखिलांड कोटि ब्रह्मांड नायक भारतीय मुख्य प्राणांतर्यामि सीता प्रतिष्ठिता पटंद्र स्वामिन् बहुपराक् व्याकरण शास्त्र प्रिया व्याकरण शास्त्र सेवा अवधारय श्री गुरुभ्यो नमः हरि ओम इति मंगलाचरणं कृत्वा गंगा संज्ञेन नैर्मल्यं रथ्याद्भिर्लभ्यते यथा वाचो विशुद्धिसिद्ध्यर्थं संगम्यन्ते गुरोग्रह इत्यत्र रथ्याद्भिः इति प्रयोगस्य साधुत्वम् इदानीं समर्थये। अत्र रथ्याद्भिः इति प्रयोगसाधुत्वम् इत्थं वर्तते। अपुशब्दस्य प्रयोगे रुक्पूरब्धुः पतामानक्ष इति सूत्रानुसारेण तत्र अकारान्तः भूत्वा रथ्यापैः इति भाव्यम्। तथापि तत्र रथ्याद्भिः इति प्रयोगः कृतः तत्कथम् इति साधुत्वम् आशङ्कते। तत्र उत्तरं दास्यन्ति मुनित्रय प्रयोगम् अनुसृत्यैव तत्र प्रयोगसाधुत्वं समर्थयते। अत्र रुक्पूरब्धुः पथामानक्षे इति सूत्रे